श्रीगरुडकवचम् अथ गरुडकवचम्। शिरो मे गरुडः पातु ललाटे विनतासुतः, नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यसूतानुजकण्ठं भुजौ पातु महाबलः, हस्तौ ककेश्वरः पातु कराग्रे तरुणाकृतिः, नखान्नखायुतः पातु कक्षौ मुक्तिफलप्रदः, स्तनौ मे विहः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजाः कटिं मे पातु वायुनः, ऊरु मे पातु उरगिरिः कुल्फौ विष्णुरथः सदा, पादौ मे तक्षः सिद्धः पातु पाताङ्कुलिंस्तथा, ऊरु पातु महावीरः जानुनी चण्डविक्रमः, जङ्गे दुण्डायुतः पातु कुल्फौ विष्णुरथः सदा, सुपर्णः पातु मे पादौ तक्षः पादाङ्कुलितथा, रोमकूपानि मे वीरो त्वचं पातु भयापः, इत्येवं कवचं दिव्यं पापघ्नं सर्वकामतं, यः पठेत् प्रादृताय विषदोषं न पश्यति, त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः, द्वादशाकं पठेत्यस्तु मुच्यते शत्रुबन्धनात्, एकेवारं पठेत्यस्तु मुच्यते सर्वकिल्बिषैः, वज्रपञ्चरनामेधं कवचं बन्धमोचनम्। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि नारायणि नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी, अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्ष मां जगदीश्वरी। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्।